హాయ్ అండి. ఈరోజు గుంటూరు ఎస్విఎన్ కాలనీ పార్కులో యోగా హాల్లో ఆర్ట్ ఆఫ్ లివింగ్ వాళ్ళు రుద్రాభిషేకం చేశారండి. చాలా హా- శ్రీ సూర్యాయ నమః ఆవాహయామి స్థాపయామి పూజయామి ఓం ఏకదంతాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో దంతే ప్రచోదయాత్ శ్రీమన్మహాగణాధిపతయే నమః ఆవాహయామి స్థాపయామి పూజయామి ఓం కాత్యాయనాయ
विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। श्रीदुर्गायै नमः। आवाहयामि स्थापयामि पूजयामि। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। श्रीशाम्ब सदाशिवाय नमः। आवाहयामि स्थापयामि पूजयामि। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। श्रीमन्महाविष्णवे नमः। आवाहयामि स्थापयामि पूजयामि। आवाहितश्री सूर्यगणपत्यं विष्णुदेवताभ्यो नमः। ध्यायामि ध्यानं समर्पयामि। आवाहयामि रत्नसिंहासनं परिकल्पयामि। पादारविन्दयोः पाद्यं समर्पयामि। हस्तयोः अर्घ्यं समर्पयामि। मुखारविन्दे आचमनीयं समर्पयामि। ॐ कृष्णस्नानं करिष्ये। ॐ आपोषितामयोपस्नानपूर्वे ददातनः महेरणाय चक्षते यो वस्तिवतमो रसस्तस्य वादयदेहनः कुशदेव मातरः तस्मारङ्गमामवो यस्य क्षयाय जिह्वधा आभोजनयथाजनः मलाकृष्णस्नानं समर्पयामि। अपक्षीरेण स्नापयिष्ये। ॐ आप्यायस्व समेतते विश्वतस्तोमविष्णियं भवापादस्य सङ्गते क्षीरस्नानं समर्पयामि। क्षीरस्नानानन्तरं शुद्धोदकेन स्नापयिष्ये। ॐ सद्योजातं प्रपद्यामि। सद्योजाताय वै नमो नमः। भवे भवेनुनादि भवे भवस्ववां भवोद्भवाय नमः। शुद्धोदकस्नानं समर्पयामि। दत्नास्नापयिष्ये। ॐ दधिघ्राग्नो अगारिसं जिष्णोरस्वस्य वाजिनः सुरभिनो मुखाकरप्रणायगुं चिदारिषद दधिस्नानं समर्पयामि। दधिस्नानान्तरं शुद्धोदकेन स्नापयिष्ये। ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतरमणाय नमो मनोन्मनाय नमः। शुद्धोदकस्नानं समर्पयामि। हृदेन स्नापयिष्ये। ॐ शुक्रवसिज्योतिरसिरे ज्योतिरेवो वत्सविदात्मनादिरचित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः घृतस्नानं समर्पयामि। घृतस्नानान्तरं शुद्धोदकेन स्नापयिष्ये। ॐ अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। शुद्धोदकस्नानं समर्पयामि। मधुना स्नापयिष्ये। ॐ मधुमातारिताय ते मधुक्षरन्ति सिन्धवः माध्येर्न सन्तोषभिः मधुमत्तमुदोषसि मधुमत्पार्थिवगुम्रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमान्नस्तु सूर्यः माध्वीर्गावो भवन्तु नः। मधुस्नानं समर्पयामि। मधुस्नानान्तरं शुद्धोदकेन स्नापयिष्ये। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। शुद्धोदकस्नानं समर्पयामि। करकरया स्नापयिष्ये। ॐ स्वादोपवस्व दिव्याय जन्मने स्वादरिन्द्राय स्वहवे दुनाम्ने स्वादरमित्राय वरुणाय वायवे बृहस्पतये नमः। शर्करया स्नानं समर्पयामि। शर्करया स्नानान्तरं शुद्धोदकेन स्नापयिष्ये। ॐ ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां
ब्रह्मा शिवो मे अस्तु सदा शिवो शुद्धोदकस्नानं समर्पयामि क्षीरं दधिकृतं चैव मधुशर्करयान्वितं पञ्चामृतं गृहाणेन जगन्नाथ नमोऽस्तु ते पञ्चामृताभिषेकस्नानं समर्पयामि वरदरः वरदेन्दुलसितं तारेण रुद्धम् एतत्तव मम स्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् सगुम्यदासन्धेः सैषा गणेशविद्या गणकऋषिः निषिद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्त्यः प्रचोदयात् एकदन्तं चतुरहस्तं वाशवङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणामूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनाम्बरः नमो प्रादपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवर्णमूर्तये नमो नमः एतदथर्वशीर्षयोधीते सब्रह्मभूयाय कल्पते स सर्वविघ्नैः बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमदीयानो दिवसकृतं पापं नाशयति प्रातरदीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापो भवति सर्वत्रादीयानो पविघ्नो भवति धर्मार्थकाममोक्षं च विन्दते इदमथर्वशीर्षमशिष्याय न धैर्यं यो यदि मोहादास्यते स पापीयान् भवति सहस्रावर्तनादिव्यङ्गाममतीते तं दमनेन साधयेत् अनेन गणपतिमभिषिञ्चति सवाग्ने भवति चतुर्थ्या मनस्नज्जपति स विद्यावान् भवति नित्यधर्मणभाग्यम् ब्रह्माद्यावरणं विद्यानभिवेदि कदाचनेति यो दूर्वाङ्कुरे यजति स वै श्रवणोपमो भवति यो लाजे यजति स यशोवान् भवति स मेधावान् भवति ब्राह्मणान् सम्यक् ग्राहयित्वा सूर्यवर्चस्वे भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा दत्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद्भवति य एवं वेद यज्ञोपनिषद परस्तिष्ठतो बाहुरिन्द्रस्तिष्ठतो जठरे अग्निस्तिष्ठतो हृदये शिवस्तिष्ठतो कण्ठे वसवस्तिष्ठन्तो वक्रे सरस्वती तिष्ठतो नासिकयोर्वायुस्तिष्ठतो नयनयोः चन्द्रादित्यौ तिष्ठेताम् कर्णयोरश्विनौ तिष्ठेताम् ललाटे रुद्रास्तिष्ठन्तो मूर्ध्यादित्यास्तिष्ठन्तो शिरसि महादेवस्तिष्ठतो शिखायां वामदेवस्तिष्ठतो पृष्ठे विनागे तिष्ठतो पुरतः शूले तिष्ठतो